श्री दुर्गा कवचम मुण्डमाला तन्त्रे श्री शिव उवाच। शृणु देवी प्रवक्ष्यामि अप्रकाश्यं महीतले श्रुत्वा पठित्वा कवचं सर्वसिद्धिमवाप्नुयात्। अथ दुर्गा कवचं। पार्वती मस्तकं पातु कपालं जगदम्बिका कपालं चापि गण्डं च दुर्गा पातु महेश्वरी। विश्वेश्वरी सदा पातु नेत्रं च शिवसुन्दरी कर्णौ नारायणी पातु मुखं नीला सरस्वती। कण्ठं मे विजया पातु वक्षो मूलं शिवप्रिया नाभिदेशं जगद्दात्री जगदानन्दवल्लभा। हृदयं चण्डिका पातु बाहु परमदेवता केशांश्च पञ्चमी विद्या सभायां पातु भैरवी। नित्यानन्दाय पातु लिङ्गं लिङ्गेश्वरी सदा। भवानी पातु मे पुत्रं पत्नी मे पातु दक्षजा। कामाख्या देहा कमलं पातु नित्यं न भोगतं महाकुण्डलिनी नित्यं पातु मे जठरं शिवा। वह्निजाया सदा यज्ञं पातु कर्म स्वधा पुनः। अरण्ये विजने पातु दुर्गा देवी रणे वने। जले पातु जगन्माता देवी त्रिभुवनेश्वरी। इत्येवं कवचं देवे दुर्गेयं राजमोहनं जपेन्मन्त्रं क्षितितले वश्यं याते महीपते। पूजया वरया भक्त्या क्रियया च विनाशिवे केवलं जपमात्रेण सिद्ध्यत्येव न संशय। या पृच्छा ते निगदिता कथिता वरवर्णिने इदानीं देवदेवेशे किं भूयः श्रोतुमिच्छसि। इति मुण्डमालातन्त्रे श्री दुर्गा कवचं सम्पूर्णम्।